ീഗുരുോ നമ നാരായണീയം പ്രഥമസ്കന്ധം ദശകം രണ്ട് ഭഗവത് രൂപവർണനം രാഗം സൂര്യസ്ലകം പ്രോദ്ഭാസി ഫാളാന്തരം തരുണ്യകുലനേത്രം ആർദ്രഹസിനാസപുടം घण्डोद्यन्मकराभकुण्डलयुगं कण्डोज्वलत् कौस्तुभं त्वद्रोभं वनमाल्यहारपडल श्रीवत्सदीप्रं भजे केयूराङ्गद कङ्कणोत्तम महाारत्नाङ्गुलीयाङ्गिद श्रीमद्बाहु चतुष्कसङ्गतकदा शङ्कारिपङ्केरुहा काञ्चित् काञ्चन काञ्चिराञ्चितलसत् पीदाम्बरालम्बिनी कालम्बे विमलाम्बुजद्युतिपदां मूर्तिं എത്രൈലോകഹീയസോതം സമ്മോഹനം കാന്തം മധുരം കാന്തിനിതുരം സൗന്ദര്യോത്തരതോപി സുന്ദരതരം ത്വദ്രൂപമാചര്യോ आचल्यं भुवनेन कस्य कुतुकम् उष्णादि विष्णो विभो तत्तादृमधुरात्मकं तव वभुः सम्प्राप्य सम्पन्मयी सा देवी नास्ते स्वभक्तेष्वपि केनास्यापद कष्टमच्युतविभो त्वद्रूपमानोज्ञगं प्रेमस्थैर्यमयात् अचाबलबलाद् भला चाबल्यवार्तोदभूत् लक्ष्मीस्तावकरामणीयकहृदै वेयं परेष्वस्तिरेत् अस्मिन्नन्यदवि प्रमाणमधुरा वश्यामि लक्ष्मीपते एतोद्यानगुणानुकीर्तन रसासक्ता हि भक्ता जनाः स्वेष्वेषा वसति स्थिरैव दैत। प्रस्तावदत्तादरा एवं भूतमनोज्ञतानवसुधा निःश्यन्दसन्दोहनं त्वद्रूपं परिचित्रसायनमयं चेतोहरं शृण्वतां सद्य प्रेरयते मतिं मदयते रोमाञ्चयत्यङ्गकं व्यासिञ्जत्यभिषीतबाष्पविसरैः आनन्दमूर्च्छोद्भवैः एवम्भूततया हि भक्त्यभिहितो योगस्य योगद्वयात् कर्मज्ञानमयात् वृषोत्तमतरो योगीश्वरैर्भीयते सौन्दर्यैगरसात्मके त्वयि खलु प्रेमप्रकर्षात्मिका भक्तिर्निःश्रममेव विश्वपुरुषैः लभ्याक्रमावल्लभा निष्कामं नियतस्वधर्मचरणम् यत्कविमयोगाभिधं तद्दूरेत्यफलं यदौपनिषद ज्ञानोपलभ्यं पुनः तत्त्वव्यक्ततया सुदुर्गमतरं चित्तस्य तस्माद् त्वत्प्रेमात्मकभक्तिरेव सततम् स्वादीयसीयसी अत्यासकर्म पड़लाचर्यन्मला बोधे भक्तिपथे तवाप्युचित मांग किं तवता क्लिष्ट्वा तर्क पथे परम तव बभु ब्रह्माख्यमन्ये पुनः चित्तात्रत्वमृते विचिन्त्य बहुभिः सिद्ध्यं दिजन्मातरैः त्वद्भक्तिस्तु कदारसामृतछरी नर्मञ्जनेन स्वयं सिद्ध्यं दे मत्क्लेशतस्तन्वती सद्यस्य करी जयत्यै विभो सैवास्तु मे त्वत्पदप्रेम प्रौढिरसाद्रता द्रुततरं वादालयादीश्वर